अथ षड्विंशः सर्गः। मुनेर्वचनमक्लीबं श्रुत्वा नरवरात्मजः राघवः प्राञ्जलिर्भूत्वा प्रत्युवाच दृढव्रतः। पितुर्वचननिर्देशात् पितुर्वचनगौरवात् वचनं कौशिकस्येति कर्तव्यमविशङ्कया। अनुशिष्टोऽस्म्ययोध्यायां गुरुमध्ये महात्मना पित्रा दशरथेनाहं नावज्ञेयं हि तद्वचः। सोऽहं पितुर्वचः श्रुत्वा शासनाद् ब्रह्मवादिनः करिष्यामि न सन्देह स्ताटकाबधमुत्तमम्। गोब्राह्मणहितार्थाय देशस्य च हिताय च तव चैवाप्रमेयस्य वचनं कर्तुमुद्यतः। एवमुक्त्वा धनुर्मध्ये बद्ध्वा मुष्टिमरिन्दमः ज्याघोषमकरोत् तीव्रं दिशः शब्देन नादयन्। तेन शब्देन वित्रस्ता स्ताटका वनवासिनः ताटका च सुसङ्क्रुद्धा तेन शब्देन मोहिता। तं शब्दमभिनिध्याय राक्षसी क्रोधमूर्छिता श्रुत्वा चाभ्यद्रवत्क्रुद्धा यत्र शब्दो विनिश्रितः। तां दृष्ट्वा राघवः क्रुद्धां विकृतां विकृताननां प्रमाणेनातिवृद्धां च लक्ष्मणं सोऽभ्यभाषत। पश्य लक्ष्मण यक्षिण्या भैरवं दारुणं वपुः विद्येरन्दर्शनादस्य भीरूणां हृदयानि च। एतां पश्य दुराधर्षां मायावलसमन्वितां विनिवृत्तां करोम्यद्य हृतकर्णाग्रनासिकाम्। नैयेनामुत्सहे हन्तुं स्त्रीस्वभावेन रक्षिताम् वीर्यं चास्या गतिं चैव हन्यामिति हि मे मतिः। एवं ब्रुवाणे रामे तु ताटका क्रोधमूर्छिता उद्यम्य बाहुं गर्जन्ति राममेवाभ्यधावत। विश्वामित्रस्तु ब्रह्मर्षिर्हुङ्कारेणाभिवर्त्स्यताम् स्वस्ति राघवयोरस्तु जयं चैवाभ्यभाषत। उद्धुन्वानारजो घोरं ताटका राघवाबुभौ रजो मेघेन महता मुहूर्तं साभ्यमोहयत्। ततो मायां समास्थाय शिलावर्षेण राघवौ अवाकिरत्सु महता ततश्चुक्रोध राघवः। शिलावर्षं महत्तस्याः शरवर्षेण राघवः प्रतिवार्योपधावन्त्याः करौ चिच्छेदपत्रिभिः। ततश्चिन्नभुजां श्रान्ता मभ्याशे परिगर्जतीं सौमित्रिरकरोत् क्रोधात् धृतकर्णाग्रनासिकाम्। ततश्चिन्नभुजां श्रान्ता मभ्यासे परिगर्जतीं सौमित्रिमकरोत् क्रोधात् हृतकर्णाग्रनासिकाम्। कामरूपधरा साधु कृत्वा रूपाण्यनेकशः अन्तर्धानं गता यक्षी मोहयन्ती स्वमायया। अश्मवर्षं विमुञ्चन्ति
भैरवं विचचारस ततस्ता भष्मवर्षेण कीर्यमाणौ समन्ततः दृष्ट्वा गाधिसुतः श्रीमा निदं वचनमब्रवीत् अलं ते घृणया राम पापैषा दुष्टचारिणी यज्ञविघ्नकरी यक्षी पुरा वर्धेत मायया बध्यतां तावदेवैषा पुरा सन्ध्या प्रवर्तते रक्षांसि सन्ध्याकाले तु दुर्धर्षाणि भवन्ति हि इत्युक्तः स तु तां यक्षीम् अश्मवृष्ट्याभिवर्षिणीम् दर्शयन् शब्दवेदित्वम् तां रुरोधससायगैः सा रुद्धा बाणजालेन मायाबलसमन्विता अविदुद्रावकाकुत्स्थं लक्ष्मणं च विनेदुषी तामापतन्तीं वेगेन विक्रान्तामशनीमिव शरेणोरसि बिव्याध सापपातममार च तां हतां भीमशङ्काशां दृष्ट्वा सुरपतिस्तदा साधु साध्वितिकाकुत्स्थं सुरश्चाप्यभिपूजयन् उवाच परमप्रीतः सहस्राक्षः पुरन्दरः सुराश्च सर्वे संहृष्टा विश्वामित्रमथा ब्रुवन् मुने कौशिकभद्रं ते सेन्द्राः सर्वे मरुद्गणाः तोषिताः कर्मणानेन स्नेहं दर्शय राघवे प्रजापतेः कृशास्वस्य पुत्रान् सत्यपराक्रमान् तपोबलभृतो ब्रह्मन् राघवाय निवेदय पात्रभूतश्च ते ब्रह्मन् स्तवानुगमने रतः कर्तव्यं सुमहत्कर्म सुराणां राजसूनुना एवमुक्त्वा सुराः सर्वे जग्मुर्हृष्टा विहायसम् विश्वामित्रं पूजयन्तः स्ततः सन्ध्या प्रवर्तते ततो मुनिवरः प्रीतस्ताटकाबधतोषितः मूर्ध्नि राममुपाघ्राय इदं वचनमब्रवीत् इहाद्य रजनीं राम बसाम शुभदर्शन मूर्ध्नि राममुपाघ्राय इदं वचनमब्रवीत् इहाद्य रजनीं राम बसाम शुभदर्शन श्वः प्रभाते गमिष्यामः स्तदाश्रमपदं मम विश्वामित्रवच श्रुत्वा हृष्टो दशरथात्मजः उवास रजनीं तत्र ताटकाया वने शुभम् उवास रजनीं तत्र ताटकाया वने सुखम् मुक्तशापं वनं तच्च तस्मिन्नेव तदाहनि रमणीयं बिबभ्राज यथा चैत्ररथं वनम् निहत्यतां यक्षसुतां स रामः प्रशस्यमानः सुरसिद्धसङ्घैः उवास तस्मिन्मुनिना सहैव प्रभातबेलां प्रतिबोध्यमानः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे षड्विंशः सर्गः